नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारत उत्पन्नानां विषये USA अधिकृतैः कृतस्य 50% निर्यातपश्चात्तले रष्याराष्ट्रं भारतस्य प्रतिरोधसाहाय्यम् आचरितुं निश्चिकाय। अमेरिका प्रतिरोधसेनायाः निर्दिष्ट 35 F इति युद्धविमानानि क्रेतुं भारतं वैमुख्यं प्राकटयत्। तत्स्थाने रष्याराष्ट्रस्य SV-750E इति सुबोय् इति पञ्चमसन्तानविमानानां क्रयार्थमेव हस्ताक्षरं कृतवान् अस्ति। भाविनि भारते येषां विमानानां तद्देशीयनिर्माणे साङ्केतिकसहकरणं च आचरेत्। आगामिनि चतुर्वर्षेषु 20तः 30 पर्यन्तविमानानि दातुं च रष्याराष्ट्र अधिकृताः न्यवेदयन्। केरळराज्ये केरला फोन इण्टर्नेट् सेवनदातॄणां संख्याः 26,2000 मार्च् मासे 3 लक्षमिति संख्यां प्रापयितुं केरला फोन संघः लक्ष्यं करोति। सर्वेषु जनेषु इण्टर्नेट् इति परस्यं प्रख्यापितायां पद्धत्याम् अधुना 1,13,000 गुणभोक्तारः सन्ति। 23,000 सर्वकारकार्यालयेषु 14,000 गृहेषु च सेवनम् अदात्। आर्थिकविषये पश्चाद्गतानां 14,000 गृहेषु अपि इण्टर्नेट् सेवनम् अदात्। अतीतदिवर्षेषु केरलसर्वकार सेक्रेटरियेट् कार्यालये नियमसभामन्दिरे च सक्रियरूपेण सेवनं ददाति इति केरला फोन मुख्यप्रायोजकः डॉक्टर सन्तोष बाबू प्रस्तौति स्म। धन्यवादः।